भावं गत इर्मया य स्वयं कर्मबन्धो। घोरं दुःखं भव भव गतो दुर्निवार करोति। तस्याप्यस्य त्वयि जिन्रवे भक्तिरुन्मुक्तये चेत् जेतुं शक्यो भवति न तया कोपरस्तापहेतु। ज्योतिरूपं दुरितनिवह ध्वान्तविध्वंसहेतु त्वामेवाहुजिनवर्चिरं तत्त्ववेद्याभियुक्ता। चेतो वासे भवसि च मम स्फारमुद्भासमानस् तस्मिन्नः कथमिव तमो वस्तुतो वस्तुमीष्टे। आनन्दाश्रुस्नपितवदनं गद्गदं चापि जल्पन् यश्चायेत त्वयि दृढमना स्तोत्रमन्त्रैर्भवन्तम्। तस्याभ्यस्तादपि च सुचिरं देहवल्मीकं ध्यान् निष्कास्यन्ते विविधविषं व्याधयकाद्रवेया। प्रागेवेह त्रिदिव भवना देश्यता भव्यपुण्यात् पृथ्वीचक्रं कनकमयतां देवनिन्ये त्वयेदम्। ध्यानद्वारं मम रुचिकरं स्वान्तगेहं प्रविष्टस् तत् किं चेत्रं जिन्वपुरिदं यत् सुवर्णीकरोषि। लोकस्यैकस्त्वमसि भगवन् निर्निमित्तेन बन्धुस् त्वय्येवासौ सकलविषया शक्तिर्प्रत्यनीका। भक्तिस्वीतां चिरमधि वसन्मामिकां चित्तशय्यां मय्युत्पन्नं कथमिव तत क्लेशयूथं सहेथा। जन्माटव्यां कथमपि मया देवदीर्घं भ्रमित्वा प्राप्तैवेयं तव नयकथा स्फारपीयूषवापी। तस्या मध्ये हिमकर हिमव्यूह शीते नितान्तं निर्मग्नमां न जहति कथं दुःखदावोपतापा। पादन्यासादपि च पुनतो यात्रया ते त्रिलोकीं हेमाभासो भवति सुरभि श्रीनिवासश्च पद्मा। सर्वाङ्गेण स्पृशति भगवन् तव्यशेषं मनो मे। श्रेय किं तत् स्वयं हर हरयन् मामभ्युपैति। पश्यन्तं त्वद् वचनममृतं भक्तिपात्र्या पिबन्तं कर्मारण्यात् पुरुषमसम् आनन्दधाम प्रविष्टम्। त्वां दुर्वारस्मरमदहरं त्वत्प्रसादैकभूमिं क्रूराकारा कथमिव रुजा कण्टका निर्लुठन्ति। पाषाणात्मा तदितरसमः केवलं रत्नमूर्ति मानस्तम्भो भवति च परस्तादृशो रत्नवर्ग। दृष्टिप्राप्तो हरति स कथं मानरोगं नराणां प्रत्यासत्तिर्यदि न भवत तस्य तच्छक्तिहेतु। हृद्यः प्राप्तो मरुदपि भवन् मूर्तिशैलोपवाही सद्यः पुंसां निर्वधिरुजा धूलिबन्धं धुनोति। ध्यानाहूतो हृदयकमलं यस्य तु त्वं प्रविष्टस्याशक्य क इह भुवने देवलोकोपकार। जानासि त्वं मम भवभवे यच्चादृक् दुःखं जातं यस्य स्मरणपि मे शस्त्रवन्निष्पिनष्टि। त्वं सर्वेश सकृप इति च त्वामुपेतोऽस्मि भक्त्या यत् कर्तव्यं तदिह विषये देव एव प्रमाणम्। प्रापद्दैवं तव नुतिपदे जीवकेनोपदिष्टै पापाचारी मरणसमये सारमेयोऽपि सौख्यम्। कसन्देहो यदुपलभते वासवश्रीप्रभुत्वम् जलपञ्जाप्यैर्मणिभिमले स्तवन्नमस्कारचक्रम्। शुद्धे ज्ञाने शुचिनिचरिते सत्यपि त्वय्यनीचा भक्तिर्नो चेदनवधिसुखा वञ्चिका कुञ्चिकेयम्। शक्योद्धाटं भवति हि कथं मुक्तिकामस्य पुंसो मुक्तिद्वारं परिदृढमहामोह मुद्राकवाटम्। प्रच्छन्नः खल्वयमघमय रन्धकारे समन्तात् पन्था मुक्ते स्थपुटितपद क्लेशगतैरगाधे। तत्कस्तेन व्रजति सुखतो देव तत्त्वावभासी। यद्यग्रे अग्रे न भवति भवद्भारती रत्नदीप। आत्मज्योतिर्निधिर्नवधि दृष्टुरानन्दहेतु कर्मक्षोणीपटलपिहितो यो न वाप्यपरेषाम्। हस्ते कुर्वन्त्यनतच्चितिरतस्तं भवद्भक्तिभाज स्तोत्रैर्बन्धप्रकृतिपरुषोद्दां धात्रीखनित्रे। प्रत्युत्पन्नानयहिमगिरे रायता चामृताब्धे या देव त्वत्पदकमलयो संगता भक्तिगङ्गा। चेतस्तस्यां मम रुचि वशादाप्लुतं क्षालिताः कल्माषं यद्भवति किमियं देव सन्देहभूमि। प्रादुर्भूत स्थिरपदसुखत् त्वामनुध्यायतो मे त्वय्येवाहं स इति मतिः उत्पद्यते निर्विकल्पा। मिथ्यैवेयं तदपि तनुते तृप्तिं भ्रेषरूपां दोषात्मानोऽप्यभिमतफला त्वत्प्रसादाद्भवन्ति। मिथ्यावादं मलमपुननुदन् सप्तभङ्गीतरङ्गैर्वागम्भोधिर्भुवनमखिलं देवपर्येति यस्ते। तस्यावृत्तिं सपदि विबुधा चेतसैवाचलेन व्यातन्वन्तः सुचिरममृता सेवया तृप्नुवन्ति। आहार्येभ्यः स्पृहयति परं यः स्वभावादहृद्य शस्त्रग्राही भवति सततं वैरिणा यश्च शक्य। सर्वाङ्गेषु त्वमसि सुभगः त्वं न शक्य परेषां तत् किं भूषावसनकुसुमै किं च शस्त्रैरुदस्त्रै। इन्द्रः सेवां तव सुकुरुतां किं तया श्लाघनं ते तस्यैवेयं भवलयकरी श्लाघ्यतामातनोति। त्वमनिस्तारी जननजलधे सिद्धिकान्तापतेस्त्वं त्वमलोकानां प्रभुरिति तव श्लाघ्यते स्तोत्रमित्थम्। वृत्तिर्वाचां परसदृशी न त्वमन्येन तुल्य स्तुत्युद्गारः कथमिव ततः त्वय्यमी न क्रमन्ते। मैवमभूवंस्तदपि भगवन् भक्तिपीयूषपुष्टास्ते भव्यानामभिमतफला पारिजाता भवन्ति। कोपावेशो न तव क्वापि देव प्रसादो व्याप्तं चेतस्तव हि परमोपेक्षयैवानपेक्षम्। आज्ञावश्यं तदपि भुवनं सन्निधिर्वैर्हारी क्वैवं भूतं भुवनतिलक प्राभवं त्वत्परेषु। देव स्तोतुं त्रिदिवगणिका मण्डलीगीतकीर्तिं तोतूर्ति त्वां सकलविषय ज्ञानमूर्तिर्जनोऽय। तस्य क्षेमं न पदमटतो जातु जोहूर्तिपन्थास्तत्त्वग्रन्थस्मरणविषय नैशमो मूर्तिमत्र। चित्ते कुर्वन् निरवधि सुख ज्ञानदृग्वीर्यरूप देव त्वां यः समयनियम आददरेण स्तवीति। श्रेयो मार्गं सखलु सुकृति तावता पूरयेत्वा कल्याणानां भवति विषय पञ्चधा पञ्चितानाम्। भक्तिप्रवह महेन्द्रपूजितपद त्वत्कीर्तनेन क्षमा सूक्ष्मज्ञानदृशोऽपि संयम भृतके हन्त मन्दावयम्। अस्माभिस्तवनच्छलेन तु परस्तव्यादरस्तन्यते स्वात्माधीनसुखैषिणां स खलु न कल्याणकल्पद्रुमा। वादिराजमनुशाब्दिकलोको वादिराजमनुतार्किकसिंह वादिराजमनुकाव्यकृतस्ते वादिराजमनुभव्यसहाय।